गुणीभूतव्यं चेति विधानम्। सामान्यतः प्राचीनाः साहित्यशास्त्रज्ञाः साहित्यशास्त्रकाराः उत्तमं मध्यमम् अधमम् इति काव्यत्रयम् अभ्युपगच्छन्ति। काव्यप्रकाशकारः अपि तादृशः, अपैदीक्षितः अपि तादृशः। जगन्नाथपण्डितः चत्वारः काव्यस्य प्रकाराः इति सिद्धान्तं प्रतिष्ठापितवान्। दर्पणकारः तथापि अत्यन्तं भिन्नः द्वौ प्रकारौ इति कथयन्नस्ति। विधानम् ध्वनिः गुणीभूतव्यङ्ग्यम्। ध्वनिशब्दस्य पञ्चसु अर्थेषु प्रयोगः अस्ति। ह्यः अस्माभिः दृष्टं ध्वनतीति ध्वनिः शब्दः, शब्दो ध्वनति शब्दो व्यञ्जयति इत्यत्र सः शब्दः ध्वनिः, अर्थः अपि ध्वनतीति व्युत्पत्त्या अर्थोऽपि ध्वनिः, अर्थः व्यञ्जकः। गतोस्तमर्कः इत्यादि वाक्येषु सन्ध्यावन्दनं कुरु इत्यादि व्यङ्ग्यार्थः यः स्फुरति तम् अर्थं व्यञ्जयति वाच्यार्थः। सूर्यः अस्तं प्राप्तवान् इत्याकारकः वाच्यार्थः सन्ध्यावन्दनं कुरु इत्यादि व्यङ्ग्यार्थं प्रतिपादयति। वाच्यः अपि ध्वनति इति सोऽपि ध्वनिः। ध्वन्यते इति ध्वनिः व्यङ्ग्यः अर्थः। ध्वन्यते अस्मिन् इति उत्पत्त्या वाक्यं ध्वनिः, ध्वननं ध्वनिः, व्यञ्जनावृत्तिः इति पञ्चधा व्युत्पत्तिः प्रदर्शिता अस्ति। पञ्चसु अर्थेषु ध्वनिशब्दस्य प्रयोगः अपि ध्वन्यालोकग्रन्थादारभ्य अस्ति। अत्र ध्वन्यते अस्मिन् इति व्युत्पत्त्या उत्तमकाव्यार्थे ध्वनिशब्दप्रयोगः। एतत् ह्यः किञ्चित् अस्माभिः विस्तरेण परिशीलितमस्ति। गुणीभूतव्यङ्ग्यम् इत्यस्ति। गुणः नाम अप्रधानः इत्यस्मिन् अर्थे शास्त्रे प्रयोगः अस्ति। गुणः अप्रधानः। तस्मात् गौणीवृत्तिः इत्यादि श्रूयते खलु। गौणीवृत्तिः गुणवृत्तिः, गुणः अप्रधानः। गौणमेतत् इत्यादिकम् उच्यते खलु अस्माभिः लोकेऽपि। गौणमेतत् अप्रधानम् इत्यर्थः। गुणीभूतव्यङ्ग्यः नाम गुणीभूतः व्यङ्ग्यः यस्मिन् काव्ये तत् काव्यं गुणीभूतव्यङ्ग्यम्। व्यङ्ग्यः अर्थः यस्मिन् काव्ये गुणीभूतः अप्रधानो जातः अस्ति तत् काव्यं गुणीभूतव्यङ्ग्यम्। क्लीवलिङ्गे प्रयोगः गुणीभूतव्यङ्ग्यम्। गुणीभूतः अप्रधानतया स्थितः व्यङ्ग्यः अर्थः यस्मिन् गुणीभूतव्यङ्ग्यम्। तत्र सः प्रथमं काव्यमिदानीं लक्षणेन दर्शयति। वाच्यातिशयिनी व्यङ्ग्ये ध्वनिस्तत् काव्यमुत्तमम्। अविधया वाच्यार्थः, लक्षणया लक्ष्यार्थः, व्यञ्जनया व्यङ्ग्यार्थः। अभिधा पुच्छभूता लक्षणम्। अभिधा पुच्छभूता लक्षणम्।
यत्र वाच्यः अर्थः वाक्यार्थं सम्पादयितुं न क्षमते तत्र वाच्यस्य स्थाने अन्यः अर्थः उपतिष्ठति, सः अर्थः लक्ष्यः। किन्तु व्यङ्ग्यार्थस्थाने तथा नास्ति। गतोस्तवर्गः इति वाक्ये प्रयुक्ते सति सूर्यः, अर्कशब्दस्य वाच्यार्थः सूर्यः, अस्तम् अगोचरताम् गतः गतवान् इति वाच्यार्थः लब्धः। वाच्यार्थः तत्र न बाधितः, वाच्यार्थः स्वयं जीवन् अस्ति, न मृतः तत्र। गङ्गायां घोषः इत्यत्र गङ्गा प्रवाहे अभिरत् ग्रामः अस्ति इति गङ्गा प्रवाहरूपी वाच्यार्थः बाधितः अस्ति। बाधिते वाच्यार्थे तस्य स्थाने गङ्गा तीर इत्याकारकः अर्थः लक्ष्यत्वेन अस्माभिः स्वीकृतः। वाच्यार्थे बाधिते अस्ति। अत्र तु सूर्यः हस्तं गच्छन् अस्ति, तद् दृष्ट्वा एव उक्तवान् पिता पुत्रं प्रति गतोस्तमर्थः। वाच्यः अर्थः नैव बाधितः। किन्तु तेन सन्ध्यावन्दनं कुरु इत्यर्थः अस्ति। व्यङ्ग्यार्थः वाच्यार्थे जीवति सति वाच्यार्थात् भिन्नः अन्यः अर्थः दृष्टः, सः व्यङ्ग्यः। तस्मात् वाच्यार्थवत् लक्ष्यार्थः अस्ति इति वक्तुं शक्यते, किन्तु वाच्यार्थात् अत्यन्तं भिन्नः व्यङ्ग्यार्थः, न संशयः। वाच्यार्थः यत्र मृदो भवति तत्र लक्ष्यार्थः कार्यं करोति। अध्यक्षः नास्ति चेत् वैस् प्रेसिडेण्ट् इति भवति, सः कार्यं करोति इति। मीमांसा सम्प्रदाये उक्तम् अभिधा उच्चभूता लक्ष्यम्, तदेव कारणम्। यतोहि यथा सर्पः भवति, सर्पस्य पृष्ठभागः एवं सर्वम् आच्छादितमस्ति चेत् पृष्ठभागः भिन्नतया दृश्यते, तद्वत् उच्चभूतभाग एव। तस्मात् वाच्यायमानः लक्ष्यार्थः। तद्दृष्ट्या सः कथयन्नस्ति, अस्य वाच्य इत्येव न। लक्ष्यार्थापि वाच्यवत्। तस्मात् वाच्यातिशयी व्यङ्ग्ये यत्र व्यङ्ग्यः अर्थः वाच्यादपि उत्कृष्टः सुन्दरः श्रेष्ठः भवति, चमत्कारकारकः भवति, तद्वाक्यं तत्पद्यं ध्वनिः इति उत्तमं काव्यम्। वाच्यादपि अधिकचमत्कारकारी इत्यत्र लक्ष्यादपि इत्यर्थः। लक्ष्यादपि इत्यपि अर्थः भवति। यतोहि वाच्यवत् लक्ष्यः इति दृष्टम् इदानीं। वाच्यवत् लक्ष्यः तस्मात् वाचातिशयिनी व्यङ्ग्ये इति स्थाने कोऽपि उच्येत् लक्ष्यातिशयिनी व्यङ्ग्ये इति अस्ति चेत् किं कुर्मः? वाचातिशयिनी व्यङ्ग्ये इत्येव अर्थः, स एव अर्थः तत्र अस्ति। व्यङ्ग्यः अर्थः यदा वाच्यार्थात् लक्ष्यार्थाच्च अधिकचमत्कारकारी अस्ति, तत् वाक्यं उत्तमकाव्यं। वाचातिशयिनी व्यङ्ग्ये ध्वनिस्तत् काव्यमुत्तमं, तस्य ध्वनिः इति नामकरणं कृतम्। व्युत्पत्तिः का अस्ति? ध्वन्यते अस्मिन् शब्दसमूहे वाक्ये।
ध्वन्यते अस्मिन् इति व्युत्पत्त्या ध्वनिः उत्तमकाव्यम्। किमर्थं तथा उच्यते? व्यङ्ग्यमुखेन यः अर्थः प्रतिपाद्यते सः अर्थः चमत्कारं जनयति। वाच्यस्तरे प्रतिपादितः अर्थः चमत्कारं न जनयति। तस्मात् विवक्षितः अर्थः यः अस्ति सः व्यञ्जनया प्रतिपाद्यते चेत् का स्थितिः उत्पद्यते? वक्तुः विवक्षितः अर्थः व्यञ्जनाद्वारा पुनः अत्यन्तं सुन्दरतया च प्रतिपाद्यते इति कारणात् सः अर्थः आस्वादस्थानं भवति। व्यङ्ग्यार्थः प्रधानः साहित्ये तथैव। अपि च व्यङ्ग्यः अर्थः नास्ति चेत् भाषायाः शोभा एव न भवति। शोभा एव न भवति। व्यङ्ग्यार्थं ये नाङ्गीकुर्वन्ति ते अत्यन्तं मूर्खाः। मा कथयतु। किमर्थम् अत्यन्तं मूर्खाः? नैयायिकाः नाङ्गीकुर्वन्ति। नैयायिकाः व्यङ्ग्यमर्थं खण्डयन्ति। अपि च अन्यान्यशास्त्रेषु अपि शाब्दबोधः इति या प्रक्रिया अस्ति, रामो ग्रामं गच्छति, रामकर्तृकं ग्रामकर्मकं गमनम् इत्यादिरूपेण शाब्दबोधः अस्ति। कथयन्ति तेषां शाब्दबोधप्रक्रियायां व्यङ्ग्यार्थः नान्तर्भूतः इति आश्चर्यम्। खेदस्थानमेव। अरे व्यङ्ग्यार्थेन व्यवहारः असकृत् चलति जीवने। गतोस्तवर्का सूर्यकर्तृकम् अर्ककर्तृकम् अस्तकर्मकं गमनं संध्यावन्दनं कुरु इति अर्थः विवक्षितः अस्ति। कुत्र स्थापितः त्वया? वदतु। संध्यावन्दनं कुरु हे पुत्र इति अर्थं विवक्ष्य गतोस्तवर्कः तर्हि सूर्यकर्तृकम् अस्तकर्मकं गमनम् इति शाब्दबोधे विवक्षितः अर्थः त्वया कुत्र निक्षिप्यते? वदतु। आलङ्कारिकाणां गोष्ठीमागत्य खण्डयतु व्यङ्ग्यार्थं स्वगोष्ठ्यां न, स्वपुत्र्याः पुत्रस्य भार्यायाः पुरस्तात् किमपि कथयति। आलङ्कारिकगोष्ठीमागत्य कथयतु। कीदृशाः एते? जम्बुकानां शृगालानां पुरस्तात् अहं सिंहः इति कथयति। सिंहस्य पुरस्तात् कथयति न भवति। व्यङ्ग्यमुखेन यः अर्थः अस्ति, महान् अर्थः अस्ति भाषायां, सर्वैरङ्गीकर्तव्यम्। पाणिनिः अङ्गीकृतवान्। कुतः अङ्गीकृतवान्? उक्तिसामर्थ्यात् लभ्यते। व्याकरणशास्त्रे उच्यते खलु उक्तिसामर्थ्यात्। पाणिनिः इत्थम् उच्चारितवान् इति कारणात् एवम् अस्माभिः अर्थः स्वीक्रियते। अरे अयं व्यङ्ग्यार्थः पाणिनिरपि स्वीकृतवान्। पाणिनिरपि मानवः नान्यः। भगवान् चेदपि मानवभाषया एव व्यवहारं कुर्यात्। मानवभाषादेव मुक्तित्रयङ्गीकरणीयम् अभिधालक्षणा व्यङ्ग्यम्। व्यङ्ग्यमुखेन यः अर्थः प्रतिपाद्यते सः अर्थः चमत्कारं जनयति। हास्यकणिकायाम् अस्माभिः स्पष्टतया ज्ञातुं शक्यते। जोक् इति उच्यते खलु अस्माभिः सामान्यलोके जोक्। तत्र अत्यन्तं प्रधानः यः अर्थः अस्ति वक्तव्यः, सः अर्थः शब्देन न उच्यते। यदि शब्देन उच्यते
हास्यं भज्यते। अत एव कश्चन किमुक्तं मया मा पृच्छतु, हास्ये उक्ते सति मया किमुक्तं न ज्ञातम् इति कथयति। पुनः वाच्यस्तरे यदा अस्माभिः उक्तं तदा एवं वा अभवत्। तेनैव स्पष्टं प्रधानः अर्थः यदा व्यङ्ग्यस्तरे प्रतिपाद्यते तदा ज्ञायते व्यङ्ग्यः अर्थः एवम् आस्वादस्थानं भवति, एवं हृदये अत्यन्तं परिणामं जनयति, परिणामातिशयं करोति ज्ञायते। मानवानामपि तथैव अस्माकम् एषः देहः यः अस्ति, अयं वाच्यवदस्ति खलु, प्रत्यक्षं दृश्यते, वाच्यायमानः अयं देहः। कस्यचित् देहादपि अन्तस्थं सत्त्वं सम्यक् अस्ति चेत् सः श्रेष्ठः। सत्त्वं यदस्ति तत् व्यङ्ग्यं साक्षात् न दृश्यते। यदि सः प्रत्यक्षभूतेन देहेन एव स्वसामर्थ्यं प्रदर्शयति सः नीचैः वर्तते। अहं सुन्दरः इति कारणात् महान् इति कथयति चेत् तु वाच्यस्तरे प्रतिपादितं सम्भवति, कुत्सितं भवति। लोकजीवनेपि तथा अस्ति। व्यङ्ग्यस्तरे स्थितं सत्त्वं यदस्ति तत् प्रशस्यते। सौन्दर्यं कश्चन अन्तरङ्गे वर्धयति चेत् लोके सः श्रेष्ठः इति गण्यते। तस्य आन्तरङ्गिकं सौन्दर्यम् अथवा सत्त्वं सः स्वयं शब्दैः न कथयति, किन्तु तस्य कृतिभिः तत् विवेच्यते। अयं बलशाली अस्ति, गुणवान् अस्ति, धार्मिकः अस्ति, कृतिभिः विवेच्यते, स्वयं न कथयति। स्वयं कश्चन प्रतिपादयति चेत् मूर्खो भवति। मया एवं कृतं, मां तादृशा महापुरुषा धीरा शूरा वीरा इति कथयति चेत् तस्य सत्त्वं यदस्ति तत् वाच्यस्तरमागतमस्ति, तत् लो क्वालिटि अस्माभिः स्वीक्रियते, तस्य क्वालिटि अत्यन्तं लो अस्ति। साहित्येपि तथैव वाच्यस्तरे एव सर्वं प्रतिपाद्यते चेत् चमत्कारकारकं न भवति, इफेक्टिव् न भवति। अपि च वाच्यस्तरे यः अर्थः प्रतिपादयितुं न शक्यः सः अर्थः व्यङ्ग्यस्तरे प्रतिपादयितुं शक्यः। वाच्यस्तरे न शक्यः। अस्मात् दर्पणकारः बहु सम्यक् उक्तवान्, व्यङ्ग्यः अर्थः अधिकचमत्कारकः इति वाच्यात्। व्यङ्ग्यः सः श्रेष्ठः, उत्तमकाव्यं वाच्यातिशयी व्यङ्ग्ये ध्वनिस्तत्काव्यमुत्तमम्। किम् अर्थम् अयं कथं लिखति? वाच्यात् अधिकचमत्कार्यं व्यङ्ग्यार्थे ध्वन्यते अस्मिन् इति व्युत्पत्त्या ध्वनिं नाम उत्तमं काव्यम्। वाच्यात् अधिकचमत्कारकारी व्यङ्ग्यार्थः यदा भवति तदा ध्वन्यते अस्मिन् इति व्युत्पत्त्या काव्यं काव्यवाक्यं दर्पणकारमते वाक्यं काव्यम् इत्युक्तवान्। वाक्यं रसात्मकं काव्यम्। तस्मात् काव्यं ध्वनिर्नाम उत्तमं, तत् काव्यं उत्तमं ध्वनिः इति नामकरणं कृतमस्ति।
ध्वनिर्नाम उत्तमं काव्यं ध्वनिकाव्यम् इत्युच्यते। अस्य सम्यक् उदाहरणं वाल्मीकिः कालिदासः। ध्वनिकाव्यस्य मूर्धन्यौ कवि वाल्मीकिः कालिदासः। प्रथमं वाल्मीकि, न संशयः, वाल्मीकि। केवलम् इदानीं प्रकाराः उच्यन्ते। पुनः चतुर्थपरिच्छेदे काव्यप्रकाराः एव चिन्तनीयं महत् किमपि नास्ति। चिन्तनीयमस्ति पञ्चमपरिच्छेदे। पञ्चमपरिच्छेदे बहु सम्यक् व्यञ्जनास्थापनं, मीमांसाशास्त्रज्ञानां, पुनः नैयायिकानाम्, आलङ्कारिकेषु अपि एकदेशीयाः सन्ति केचन, तेषां च सम्यक् खण्डनमस्ति। चिन्तनीयः भागः। अत्र तथा तावत् चिन्तनीयं किमपि नास्ति, प्रकाराः केवलं। पुनः भेदौ ध्वनेरपि द्वाउदीरितौ लक्षणाभिधानमूलौ अविवक्षितवाच्योऽन्यो विवक्षितान्यपरवाच्यश्च। ध्वनिः उत्तमं काव्यं, प्रथमं काव्यं। तत्र व्यङ्ग्यः अर्थः एव वाच्यार्थादपि चमत्कारशाली अस्ति, प्रधानः अस्ति उत्तमकाव्यं। गुणीभूतव्यङ्ग्यकाव्ये तथा न भवति। गुणीभूतव्यङ्ग्यकाव्ये व्यङ्ग्यार्थः वाच्यार्थात् न्यूनचमत्कारशाली भवति। व्यङ्ग्यः अर्थः तिष्ठति, किन्तु वाच्यार्थः एव सुन्दरः। केचन तथा सन्ति। विद्वांसः इव दृश्यन्ते न विद्वान्। विशालित्यादिकं श्रुत्वा आगच्छति गोष्ठीं, ओ भाषेतयं, ओ अध्ययनं कृतवान् इति दृश्यते वाक्यदृष्टिः। यदा मैक् स्वीकृतवान् ज्ञायते किमपि न जानाति। वाच्यस्तरे सौन्दर्यं, व्यङ्ग्यस्तरे किमपि नास्ति। द्वितीयस्तरीयं काव्यं। व्यङ्ग्यः अर्थः यः अस्ति सः अर्थः गुणीभूतः, वाच्यार्थः सुन्दरः। तथा सिंहो माणवकः इत्यादि स्थले तथैव अस्ति। सिंहो माणवकः, अयं बालकः सिंहः अस्ति उक्तवन्तं दृष्ट्वा लक्ष्यार्थः तत्र लब्धः, अयं सिंहसमानः अस्ति, सादृश्यसम्बन्धः अस्ति, सिंहसमानः। व्यङ्ग्यार्थः कः अस्ति? अयं बालकः अत्यन्तं शूरः, बहु शूरः। सिंहसमानः चेत् कया दृष्ट्या? शौर्यदृष्ट्या। अयम् अत्यन्तं शूरः इति व्यङ्ग्यार्थः लब्धः। अयम् अत्यन्तं शूरः इति इत्याकारकः यः व्यङ्ग्यार्थः अस्ति, तदपेक्षया अयं सिंहः इति अर्थः सुन्दरः, वाच्य एव सुन्दरः। ईदृशं स्थलं द्वितीयं काव्यम् इति काव्यशास्त्रे गण्यते। न्यूनचमत्कारकारी अस्ति व्यङ्ग्यार्थः। कवीनां वाक्यं बहु विशिष्टं। काव्यस्य पुनः साहित्यशास्त्रस्य अध्ययनेन शब्दानाम् अर्थप्रतिपादनस्य
स्वभावः कीदृशः इति स्पष्टं ज्ञाने, अन्यत्र तथा न ज्ञाने। शब्दः कथमर्थं प्रतिपादयति, शब्दानाम् अर्थप्रतिपादन स्वभावः। अस्य ध्वनेः द्वौ भेदौ लक्षणामूलध्वनिः अभिधामूलध्वनिः अथवा अभिधामूलध्वनिः लक्षणामूलध्वनिः। विवक्षितान्यपरवाच्यध्वनिः अविवक्षितवाच्यध्वनिः। ध्वन्यालोकग्रन्थे ईदृशानां शब्दानां प्रयोगः अस्ति। लक्षणामूलध्वनिः नाम यत्र लक्ष्यार्थात् परं ध्वन्यर्थः व्यङ्ग्यः अर्थः स्वीक्रियते तद्वाक्यं लक्षणामूलध्वनिः। अर्थात् ध्वनिरूपस्य व्यङ्ग्यरूपस्य अर्थस्य उन्मीलने लक्ष्यार्थस्य उल्लासः कारणम्। लक्ष्यार्थोल्लासात् परं व्यङ्ग्यार्थोल्लासः भवति चेत् लक्षणामूलध्वनिः। अभिधामूलध्वनिः वाच्यार्थात् परं व्यङ्ग्यार्थः स्वीक्रियते चेत् अभिधामूलध्वनिः। अभिधया वाच्यः लभ्यते। अभिधा यदा कार्यं करोति ततः परं व्यङ्ग्यं प्रतिपादयति, तत्र अभिधामूलध्वनिः। अभिधामूलं यस्य स अभिधामूलध्वनिः, लक्षणामूलं यस्य स। लक्षणामूलध्वनिः तयोः पर्यायशब्दत्वेन द्वौ शब्दौ प्रयुक्तमस्ति। विवक्षितान्यपरवाच्यध्वनिः इत्युच्यते। विवक्षितान्यपरवाच्यध्वनिर्नाम एतत् भवन्तः लिखन्तु। विवक्षितः, विवक्षितश्च, असौ अन्यपरः, वाच्यः, यस्मिन् अविवक्षितः वाच्यः यस्मिन्। विवक्षितान्यपरवाच्यध्वनिः नाम अभिधामूलध्वनिः। किमर्थं तथा उच्यते? अभिधामूलध्वनौ वाच्यः अर्थः अपि विवक्षितः। विवक्षितः अस्ति वाच्यः अर्थः, किन्तु सः अन्यपरः, अन्यमर्थं प्रतिपादयति, स्वयं न विश्राम्यते। विवक्षितश्च असौ अन्यपरः वाच्यः यस्मिन् सः अविवक्षित अन्यपरवाच्यध्वनिर्नाम अभिधामूलध्वनिः। एतादृशज्ञानेन अस्माकं वाक्ये
कौशलं वर्तते, वाक्यरचनायां कौशलं वर्तते। एतादृशं चिन्तनं प्रथमं कृतवान् ध्वनिकारः। पश्यन्तु, विवक्षितश्च असौ अन्यपरः वाच्यः, यथा गतोस्तमः। गतोस्तमर्कः इत्यत्र सूर्यः अस्तं प्राप्तवान् इत्याकारकः अर्थः वाच्यः, स च विवक्षितः अस्ति। अविवक्षितश्चेत् बाध्यते। एकस्मिन् स्तरे सः विवक्षितः, किन्तु सः स्वस्मिन् न विश्राम्यते। यथा रामो ग्रामं गच्छति, तत्र रामः ग्रामं गच्छति इत्यत्र यः वाच्यः अर्थः प्रतिपादितः सः स्वस्मिन्नेव शान्तो भवति। अत्र न तथा। सूर्यः अस्तं प्राप्तवान् इत्याकारकः अर्थः सन्ध्यावन्दनं कुरु इत्याद्यर्थपरः। तावत्पर्यन्तं तस्य स्पन्दनं तिष्ठति। व्यङ्ग्यार्थोत्पत्तिपर्यन्तं तस्य स्पन्दनं तिष्ठति, एक्टिविटी तिष्ठति। तस्मात् अन्यपरः व्यङ्ग्यपरः इत्यर्थः। अन्यपरः व्यङ्ग्यपरः। विवक्षितश्च अन्यपरः वाच्यः, तत्र वाच्यः विवक्षितः किन्तु अन्यपरः व्यङ्ग्यपरः अस्ति। विवक्षित अन्यपरवाच्यत्वं लक्षणामूलध्वनिर्भवति। अविवक्षितः वाच्यः यस्मिन्, तत्र वाच्यः अर्थः न विवक्ष्यते वक्त्र। यथा गङ्गायां घोषः, गङ्गा प्रवाहे घोषः अस्ति इत्याकारकः अर्थः न विवक्ष्यते। गङ्गा तीरे घोषः इत्याकारकः अर्थः विवक्ष्यते। तस्मात् तत्र वाच्यः अर्थः बाध्यते, न विवक्ष्यते। अविवक्षितः वाच्यः यस्मिन्, लक्षणामूलध्वनिः। वाच्यः अर्थः तत्र न विवक्षितः। मुखपद्मं, हृदयकमलं, पादकमलं, वाच्यः अर्थः न विवक्षितः। लक्षणास्थले तदेव, अत एव लक्षणा इति स्वीक्रियते। अन्यथा लक्षणा इति स्वीकारस्य आवश्यकता एव न आपतति। तदेव तेन उक्तं कारिकायाम्। अविवक्षितवाच्योऽन्यो विवक्षितान्यपरवाच्यश्च, तस्यैव वर्णनं कृतवान्। भेदौ ध्वनेरपि द्वावदीरितौ लक्षणाभिधानौ अविवक्षितवाच्योऽन्यो विवक्षितान्यपरवाच्यश्च, तस्यैव नामकरणं कृतं। तत्र अविवक्षितवाच्यो नाम लक्षणामूलो ध्वनिः। एतदेव अस्माभिः इदानीं दृष्टम्। अविवक्षितवाच्यः नाम लक्षणामूलध्वनिः। कुतः तथा उच्यते? तत्र वाच्यार्थः नैव विवक्षितः। लक्षणामूलत्वादेव अत्र वाच्यम् अविवक्षितं बाधितस्वरूपम्। तथैव उक्तवान्। लक्षणामूलत्वादेव, लक्षणात्र प्रवर्तते, लक्षणात्र अस्ति इति कारणादेव अत्र वाच्यं नैव विवक्षितम्। बाधितस्वरूपं वाच्यम्, अर्थात् बाधितं तिरस्कृतम् अस्ति इत्यर्थः। वक्त्रायः अर्थः न विवक्ष्यते, सः अर्थः तिरस्कृत एव।
विवक्षित अन्यपरवाच्य वाच्यस्तु अभिधामूलः। अतएव अत्र वाच्यं विवक्षितम्। विवक्षितश्च असौ अन्यपरः अस्ति वाच्य। यस्मिन् वाक्ये विवक्षितान्यपरवाच्यौ ध्वनिः उत्तमकाव्यम्। सरलमुदाहरणं गतोस्तमर्थः। व्यङ्ग्यार्थ परः अस्ति वाच्यार्थ न बाधितः, लक्षणा न प्रवर्तते। नैयायिकाः केचन उक्तवन्तः अलङ्कारिकाः मूर्खाः सन्ति। कवीनां वाक्यानि कानिचन दृष्ट्वा ग्रन्थान् कृतवन्तः। व्यङ्ग्यार्थः इति भिन्नः कोऽपि अर्थः अस्ति इति भ्राम्यन्ति। भ्रमः अस्ति। तैः प्रतिपादितः व्यङ्ग्यः अर्थः सः लक्ष्येव इति उक्तवन्तः। कः उक्तवान्? जयन्तभट्टः, काशीपण्डितः, पृच्छतु गत्। काशीपण्डितः कस्मिन् ग्रन्थे प्रतिपादितवान्? न्यायमञ्जरी। जयन्तभट्टः तेषां हृदयं नास्ति। मुखं चन्द्र एव अस्ति, हृदयं कमलम् इव अस्ति इति प्रतिपादितम्। इव शब्दस्य सादृश्यम् अर्थः अस्ति। कथम्? ओ हृदयमपि पृथिवी, कमलमपि पृथिवी। अवगच्छति? पृथिवीत्वात् साम्यं विवक्षितं। सम्यक् उक्तं। विदुषामपि मौर्ख्यं नाम एव। पश्यन्तु, गतोस्तमर्कः इति वाक्ये लक्षणायाः प्रवृत्तिरेव नास्ति, किन्तु व्यङ्ग्यार्थेन व्यवहारः अस्ति। तर्हि कथं लक्ष्ये अन्तः स्यात्? व्यङ्ग्यार्थः न अन्तर्भवति। एतत् सर्वं पञ्चमपरिच्छेदे विस्तरेण परिशील्यते। कथम् अर्थस्वरूपं, कथं शब्दः अर्थं प्रतिपादयति, सम्यक् परिशील्यते। अपि च केचन अद्यापि सन्ति नैयायिकाः, केचन अत्यन्तम् आत्मीयाः अपि सन्ति। ते कथयन्ति अस्माकं पदार्थशास्त्रं, पदशास्त्रं, व्याकरणशास्त्रम् अस्माकं पदार्थशास्त्रं, वैयाकरणाः अर्थं न जानन्ति। मया उक्तं भवता तथा न वक्तव्यं। वैयाकरणाः अर्थं सम्यक् जानन्ति। पुनः सः उक्तवान् वैयाकरणाः केवलं शब्दान् जानन्ति, किन्तु अर्थान् न जानन्ति। अर्थज्ञानम् आवश्यकं चेत् न्यायशास्त्रम् अध्येतव्यम्। अयं काश्यां स्थितः महान् न्यायिकः। न्यायशास्त्रे शब्दानाम् अर्थाः सन्ति वा? व्याकरणशास्त्रे अर्थाः, ये शब्दाः उत्पादिताः सन्ति तेषाम् अर्थाः सन्ति वा? न्यायशास्त्रे पदार्थशब्दस्य भिन्न एव अर्थः अस्ति। पदार्थशास्त्रमिति न्यायशास्त्रस्य नाम यदस्ति भिन्ना एव विवक्षति। पदार्थः वस्तु। सप्तपदार्थाः इति उक्तवन्तः। एवं भ्रमं जनयन्ति। पदार्थानां शब्दार्थाः, एवं वृथा भ्रमं जनयन्ति। तथा न भवति। न्यायशास्त्रे शब्दानाम् अर्थः कः इत्यत्र किमपि नास्ति। तत् प्रमाणशास्त्रं सम्प्रदाये प्रसिद्धमस्ति। तथा वर्तते प्रमाणशास्त्रम्।
अर्थशास्त्रम् अन्यपरं व्यङ्ग्यनिष्ठम् इत्युक्तवान् अन्यपरं नाम व्यङ्ग्यनिष्ठम् व्यङ्ग्ये तस्य अन्तिमम् अवसानं भवति अथवा विरामः भवति व्यङ्ग्ये वाच्यस्य अर्थस्य विश्रान्तिः व्यङ्ग्यार्थे प्राप्ते सति भवति अन्यपरं नाम व्यङ्ग्यनिष्ठम् इत्यर्थः अत्र हि वाच्योर्थः स्वरूपं प्रकाशयन्नेव व्यङ्ग्यार्थस्य प्रकाशः दर्पणकार अत्र किञ्चित् विवृणोति अत्र हि वाच्यः अर्थः स्वरूपं प्रकाशयन्नेव व्यङ्ग्यार्थस्य प्रकाशः अभिधामूलध्वनिः इति यः प्रकारः अस्ति तत्र वाच्यः अर्थः यः अस्ति सः स्वरूपं प्रकाशयन् अर्थात् आत्मानं स्वम् एव दर्शयन् व्यङ्ग्यार्थमपि दर्शयति यथा प्रदीपः घटं दर्शयति कथम् आत्मानं प्रदर्शयन् दर्शयति प्रदीपः नाम दीपः दीपः यदा ज्वलति तदा प्रथमम् आत्मानं प्रदर्शयति आत्मानं प्रदर्शयन् पुरस्तात् स्थितं पदार्थमपि प्रकाशयति तथा एव अत्र वाच्यः अर्थः स्वरूपं प्रकाशयन् एव व्यङ्ग्यार्थस्य प्रकाशकः भवति यथा प्रदीपो घटस्य प्रदीपः अभिधामूलस्य बहुविषयतया पश्चान्निर्देशः यत् स्वल्पमस्ति तत् पूर्वं क्रियते अधिकं यदस्ति तत् परं क्रियते ग्रन्थेषु तथैव तत् अस्ति खलु सूची कटाहन्यायः उच्यते सूची कटाहन्यायः कटाहः नाम बृहत् पात्रं सूची नाम सूची एव ज्ञायते भवति कश्चन लोहकारः अस्ति सः आर्डर् स्वीकृतवान् एकस्मिन्नेव क्षणे आर्डर् स्वीकृतवान् जनैः एकं बृहत् पात्रम् आवश्यकम् इति कोऽपि उक्तवान् अड्वान्स् प्रदत्तवान् वा दत्तवान् बृहत् पात्रम् अन्यः आगतवान् मम शीघ्रम् आवश्यकमस्ति सूची आवश्यकी अस्ति इति उक्तवान् तस्मिन्नेव क्षणे तदा सः किं कृतवान् सूचीं प्रथमं कृतवान् झटिति समाप्य सौकर्यमस्ति तत्र क्रियते चेत् तथैव अभिधामूलध्वनिः लक्षणामूलध्वनिः इति सामान्यतः क्रमः अनुक्रमः वाच्यार्थः प्रथमः अभिधा प्रथमा मुख्यावृत्तिः शब्दस्य स्वाभाविकी वृत्तिः नेचुरल शब्दस्य लक्षणावृत्तिः वक्त्रा शब्दोपरि समारोपिता कृत्रिमा तस्मात् प्रथमं वाच्यार्थः अभिधामूलध्वनिः प्रथमं प्रतिपादनीया अस्ति किन्तु बहुविषयतया विषयः तस्य बहु महान् अस्ति इति कारणात् पश्चान्निर्देशः परं प्रतिपाद्यते तर्हि सम्प्रति लक्षणामूलध्वनिः प्रतिपाद्यते लक्षणामूलध्वनेः कायः स्वल्पीयः अस्ति महान् कायः नास्ति स्वल्पकायः लक्षणामूलध्वनिः द्वौ एव प्रकारः अविवक्षितवाच्यस्य भेदौ आह भेदौ अविवक्षितवाच्यः नाम लक्षणामूलध्वनिः अविवक्षितः वाच्यः यस्मिन्
अविवक्षितवाच्यस्य भेदौ आह। आह नाम वदति। अविवक्षितवाच्यस्य भेदौ आह। अर्थान्तरं संक्रमिते वाच्येत्यन्तं तिरस्कृते अविवक्षितवाच्योऽपि ध्वनिर्वैविध्यम् उच्यते। लक्षणा स्थले अस्माभिः एतावत्पर्यन्तम् एतत् न लक्षितं यत् अत्र अर्थान्तरे संक्रमणं पुनः अत्यन्त तिरस्कारः। इदानीं दृश्यते वाक्ये तथा असम्भवति। अर्थान्तर संक्रमणम् अत्यन्त तिरस्कारः इति द्वयं भवति। अर्थान्तरे संक्रमिते वाक्ये अत्यन्तं तिरस्कारः। वाच्यार्थः कदाचित् अर्थान्तरं संक्रमितो भवति, कदाचित् अत्यन्तं तिरस्कृतो भवति। एवमस्ति। उदाहरणं परिशीलयामश्चेत् स्पष्टं ज्ञायते। अर्थान्तरे संक्रमणम् अन्यत् वाच्यस्य। वाच्यः अर्थः कदाचित् अत्यन्तं तिरस्क्रियते, अत्यन्तं बाध्यते। उभयत्रापि लक्षणा अस्ति एव। लक्षणा तु अस्ति, किन्तु लक्षणायाः स्वरूपे भेदः अस्ति। अविवक्षितवाच्यो नाम ध्वनिः अर्थान्तरसंक्रमितवाच्यः अत्यन्त तिरस्कृतवाच्यश्चेति द्विविधः। यत्र स्वयम् अनुपयुज्यमानः मुख्यः अर्थः स्वविशेषरूपे अर्थान्तरे परिणमति, तत्र मुख्यार्थस्य स्वविशेषरूप अर्थान्तर संक्रमितत्वात् अर्थान्तर संक्रमितवाच्यत्वम् एवं भवति। उदाहरणं प्रथमं परिशीलयामः, तदा अर्थः ज्ञायते। दर्पणकारस्य विवरणं यदस्ति श्लोके ज्ञाते सति स्वयमेव ज्ञातं भवति। कश्चन प्राचीनः एव श्लोकः कस्यैति न ज्ञायते। कदली कदली, करः करः, करिराजकरः करिराजकरः, भुवनत्रितयेऽपि बिभर्ति तुलामिदमूरुयुगं न च मूरुदृशः। त्रोटकच्छन्दः इति भवद्भिः छन्दशास्त्रे किञ्चित् दृष्टं। त्रोटकम् इति छन्दः अस्ति। त्रोटकच्छन्दस्य इति कदली कदली, करवः करवः, करिराजकरः करिराजकरः, भुवनत्रितयेऽपि बिभर्ति तुलामिदमूरुयुगं न च मूरुदृशः। ईदृशछन्दस्सु अन्तिमवर्णे अनुस्वारः स्यात् अथवा सम्बोधनं स्यात् अथवा दीर्घवर्णः स्यात्, अन्यथा उच्चारः सम्यक् न भवति, गतिः सम्यक् न भवति। ईदृशछन्दस्सु अन्तिमवर्णः दीर्घवर्णः आ ए इ इत्यादि। विसर्गः अवश्यं न भवेत्, भवति चेत् उच्चारः सम्यक् न भवति। करिराजकरः करिराजकरः, करिराजकरं करिराजकरम्, उच्चारः सम्यक् भवति खलु, तालः सम्यक् लभ्यते। चमूरुदृक् इति शब्दः अत्र चमूरुदृक्। चमू नाम
चमूरु चमूरुदृक् इत्यस्य अर्थः लिखितः अस्ति लक्ष्म्याख्याने। मृगः एव विशिष्टः मृगः कोऽपि स्यात् मम शङ्का। मृगः एव, मृगेऽपि नाना प्रकाराः सन्ति। कृष्णमृगः एवं हरिणः एवं प्रकाराः सन्ति। तत्र चमूरु इति कश्चन मृगप्रकारः, मृग एव, हरिणः एव। चमूरु दृक् नाम नेत्रं। तत्र चमूरु दृक्किव दृक् यस्याः सा चमूरु दृक्, तस्याः चमूरुदृशः। सुन्दर्या कस्याश्चित् सुन्दर्या। इदम् ऊरुयुगम्। इदम् ऊरु नाम ऊरुभागः, ऊरुयुगम् ऊरुद्वयम्। तत् भुवनत्रितयेऽपि तुलाम् अबिभर्ति। भुवनत्रये त्रिषु लोकेषु अपि तुलां सादृश्यं न बिभर्ति, न धारयति, अर्थात् अस्य सादृश्यं नास्ति। सः कुतः उक्तवान् तथा? कदली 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 वृक्षः यः अस्ति, कदली कदली करभः, करभः नाम अयं भागः, अस्माकम् अयं भागः करभः। इतः आरभ्य एतावत् विशिष्य अयं भागः सामुद्रिकशास्त्रे उच्यते करभः, करभभागः। करभः करभः एव। करिराजकरः, करिराजः नाम गजराजः अस्ति, तस्य करः शुण्डः दण्डः करः इति। तादृशः करः अस्ति इति कारणात् करी अस्ति इति शब्दः। करिराजकरः करिराजकर एव। अर्थात् कस्याश्चित् सुन्दर्याः ऊरुद्वयं वर्णयति अयं, सादृश्यं वर्णयितुम् उद्युक्तः, सादृश्यं न लभ्यते। किमर्थम्? कदलीवृक्षवधूर्वस्तु इति वर्णयामि वा इति चिन्ता न भवति। यतोहि कदलीवृक्षः इति चिन्तितवान्, कदली कदली, करभः करभः, अस्य सादृश्यं ददामि वा? एवमाकृतिः अस्ति करभः, तावत् सम्यक् न इत्यर्थः। करिराजकरः करिराजकर। पश्यतु, कदली अस्ति, रम्भा वृक्षः। द्वितीय कदली शब्दः अस्ति, कदली कदली। विवक्षायां कः अर्थः अस्ति? कदली वृक्षः अयं, कदली कदली। कदली इत्यत्र सामान्यतः कदली वृक्षः गृहीतः। द्वितीय कदली शब्दः यः अस्ति, अत्र लक्षणः अस्ति। कथमस्ति? अत्र जाड्यादि कुत्सित धर्मयुक्तः अयं, तस्मात् त्यज्यते कदली वा कदली। सादृश्यं प्रतिपादयितुं तद् न स्वीक्रियते इत्यर्थः। दर्पणकारः सम्यक् विवरणं दीयते।
लक्षणापि कुतः इत्यप्यस्ति। कुतः लक्षणं तदप्यस्ति। अग्रिमवर्गे सोमवासरे